ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। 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 ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्।
ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ
दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ
दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगंबराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ
दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्। ॐ दत्तात्रेय विद्महे दिगम्बराय धीमहि तन्नो दत्तः प्रचोदयात्।